वयं पूकानो यथा मित्रमदितिं दक्षमस्त्रिघम् अर्जमणं वरुणगुं सोमव्रतेन नुवस्ताम् हरिः ॐ युवासुवासा अपरिवीति आगात् सौश्रेयान् भवति जायमानः तन्धीरासः कवय उन्नयन्ति स्वाध्यो मनसा देवयन्तः पुरुष एवेदगुं सर्वं यद्भूतं जक्षभाव्यम् उतामृतत्वस्ये नो जदन्ये नातिरोहति एतावानस्य महिमातो यायांश्च पुरुषः पादोस्य विश्वा भूतानि त्रिपा दस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोस्येह भवत्पुनः ततो विख्वं विक्रामत्सा शनान शने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यर्च्यत पश्चात् भूमिमथो पुरः तस्माद् ज्ञात् सर्वभूताः संभृतं प्रेकदाज्यम् पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद् ज्ञात् सर्वभूतरेचः सामानि जजीरे छन्दा गुंसि जजीरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचो धृतिश्च जजी